श्रीगणेशाय नमः। अथ श्री संतान गणपति स्तोत्र। नमोस्तु गणनाथाय सिद्धिबुद्धियुताय च सर्वप्रदाय देवाय पुत्रवृद्धिप्रदाय च गुरुदराय गुरवे गोप्त्रे गुह्यासिताय ते गोप्याय गोपिताशेष भुवनाय चिदात्मने विश्वमूलाय भव्याय विश्वसृष्टिकराय ते नमो नमस्ते सत्याय सत्यपूर्णाय शुण्डिने एकदन्ताय शुद्धाय सुमुखाय नमो नमः। प्रपन्नजनपालाय प्रणतार्तिविनाशिने शरणं भव देवेश सन्ततिं सुदृढा कुरु। भविष्यन्ति च ये पुत्रा मत्कुले गणनायक ते सर्वे तव पूजार्थं निरतः शूरवरो मतः। पुत्रप्रदमिदं स्तोत्रं सर्वसिद्धिप्रदायकम्। अथ श्री शनि स्तोत्रम्। ॐ अस्य श्री शनैश्चर स्तोत्रस्य दशरथ ऋषिः शनैश्चरो देवता त्रिष्टोपछन्दः शनैश्चर प्रीत्यर्थं जपे विनियोगः। दशरथ उवाच कोळोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुराः किं पुरुषोरगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशाः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्माशगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधा ऋग्यजुःसाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि दश नामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचिद् भविष्यति। अथ श्री राहु स्तोत्रम्।
नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहम्। नमस्ते सर्वभक्ष्याय घोररूपाय वै नमः। त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवः। मर्त्यलोके भवान् प्रीतः संसारजनतारकः। कूटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशात् भस्मी भवन्ति क्षणमात्रकम्। धूम्रवर्णो भवान् राहु रक्ताक्षः पिङ्गलोपमः। क्रूरग्रहस्तथा भीमो यमरूपो महाबलः। यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके दशमैकादशे चैव तस्य श्रेयः करोत्पलम्। अन्नं खड्गं च यद्दत्तं राहवे सुफलप्रदम्। पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत्। कृमिकीटपतङ्गेषु चरन्तं सचराचरम्। गोदानं भूमिदानं च ह्यन्नं वस्त्रं च दापयेत्। सौवर्णरौप्यदानं च कन्यादानं च तत्क्षणात्। एतद्दानं च सम्पूर्ण राहुमोक्षकरं नृणाम्। अस्य स्तोत्रस्य माहात्म्यात् राहुपीडा विनश्यति। रक्ताक्षो धूम्रवर्णाभो विजितारिर्महाबलः। अबाहुश्चान्तरिक्षस्थः सौराहुः प्रीयतां मम। अथ श्री केतु स्तोत्र। ॐ अस्य श्री केतुस्तोत्र महामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः। केतुर्देवता केतुप्रसादसिद्ध्यर्थे जपे विनियोगः। गौतम उवाच मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतुः स्तोत्रमनुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम्। गुह्याद्गुह्यतमं केतुः ब्रह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षश्च चतुर्थो ज्ञानदायकः पञ्चमः कपिलाक्षश्च षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भश्च धूम्रवर्णोष्टमस्तथा नवमः कृत्तकण्ठश्च दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशैते महाक्रूराः सर्वोपद्रवकारकाः पर्वकाले पीड्यन्ति दिवाकरनिशाकरौ नाम द्वादशकं स्तोत्रं केतोरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतुः प्रसीदति कुलुक्थ्यधान्ये विलिखेत् षट्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिखेत् च विधानतः नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनं केतुः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां
चित्रातारे प्रदापयेत् दानेनानेन सुप्रीतः केतुः स्यात् तस्य सौख्यदः वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचित् भयं भवेत्। अथ श्री नवग्रह स्तोत्रम्। जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति। नरनारी नृपाणां च भवेद्दुःस्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनम् ग्रहनक्षत्रजः पीडास्तस्कराग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो ब्रूते न संशयः। अथ श्री हनुमत् स्तोत्रम्। नमः श्रीरामभक्ताय अक्षविध्वंसनाय च नमो रक्षः पुरीदाः कारिणे वज्रधारिणे जानकी हृदयत्राण कारिणे करुणात्मने सीताविरहतप्तस्य श्रीरामस्य प्रियाय च नमोऽस्तु ते महावीर रक्षास्मान्मज्जतः क्षितौ नमो ब्रह्मणदेवाय वायुपुत्राय ते नमः नमोऽस्तु रामभक्ताय गोब्राह्मणहिताय च नमोऽस्तु रुद्ररूपाय कृष्णवक्त्राय ते नमः अञ्जनीसूनवे नित्यं सर्वव्याधिहराय च नागयज्ञोपवीताय प्रबलाय नमोऽस्तु ते स्वयं समुद्रतीर्णाय सेतुबन्धनकारिणे श्रीगणपति शनि राहु केतु नवग्रह हनुमत् देवार्पणमस्तु। अथ श्री संतान गणपति स्तोत्रम्। नमोऽस्तु गणनाथाय
सिद्धिबुद्धियुताय च सर्वप्रदाय देवाय पुत्रवृद्धिप्रदाय च गुरुदराय गुरवे गोप्त्रे गुह्यासिताय ते गोप्याय गोपिताशेष भुवनाय चिदात्मने विश्वमूलाय भव्याय विश्वसृष्टिकराय ते नमो नमस्ते सत्याय सत्यपूर्णाय शुण्डिने एकदन्ताय शुद्धाय सुमुखाय नमो नमः प्रपन्नजनपालाय प्रणतार्तिविनाशिने शरणं भव देवेश सन्ततिं सुदृढा कुरु भविष्यन्ति च ये पुत्रा मत्कुले गणनायक ते सर्वे तव पूजार्थं निरतः शूरवरो मतः पुत्रप्रदमिदं स्तोत्रं सर्वसिद्धिप्रदायकम् अथ श्री शनि स्तोत्रम्। ॐ अस्य श्री शनैश्चर स्तोत्रस्य दशरथ ऋषिः शनैश्चरो देवता त्रिष्टोपछन्दः शनैश्चर प्रीत्यर्थं जपे विनियोगः। दशरथ उवाच कोळोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुराः किं पुरुषोरगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशाः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्माशगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधा ऋग्यजुःसाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि दश नामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचिद् भविष्यति। अथ श्री राहु स्तोत्रम्। नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहम्। नमस्ते सर्वभक्ष्याय घोररूपाय वै नमः।
त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवः। मर्त्यलोके भवान् प्रीतः संसारजनतारकः। कूटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशाद्भस्मी भवन्ति क्षणमात्रकाम्। धूम्रवर्णो भवान् राहु रक्ताक्षः पिङ्गलोपमः। क्रूरग्रहस्तथा भीमो यमरूपो महाबलः। यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके दशमैकादशे चैव तस्य श्रेयः करोत्पलम्। अन्नं खड्गं च यद्दत्तं राहवे सुफलप्रदम्। पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत्। कृमिकीटपतङ्गेषु चरन्तं सचराचरम्। गोदानं भूमिदानं च ह्यन्नं वस्त्रं च दापयेत्। सौवर्णरौप्यदानं च कन्यादानं च तत्क्षणात्। एतद्दानं च सम्पूर्ण राहुमोक्षकरं नृणाम्। अस्य स्तोत्रस्य माहात्म्यात् राहुपीडा विनश्यति। रक्ताक्षो धूम्रवर्णाभो विजितारिर्महाबलः। अबाहुश्चान्तरिक्षस्थः सौराहुः प्रीयतां मम। अथ श्री केतु स्तोत्र। ॐ अस्य श्री केतुस्तोत्र महामन्त्रस्य वामदेव ऋषिः अनुष्टुप् केतुर्देवता। केतुप्रसादसिद्ध्यर्थे जपे विनियोगः। गौतम उवाच मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतुः स्तोत्रमनुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम्। गुह्याद्गुह्यतमं केतुः ब्रह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षश्च चतुर्थो ज्ञानदायकः पञ्चमः कपिलाक्षश्च षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भश्च धूम्रवर्णोष्टमस्तथा नवमः कृत्तकण्ठश्च दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशैते महाक्रूराः सर्वोपद्रवकारकाः पर्वकाले पीड्यन्ति दिवाकरनिशाकरौ नाम द्वादशकं स्तोत्रं केतोरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतुः प्रसीदति कुलुक्थ्यधान्ये विलिखेत् षट्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिखेत् च विधानतः नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनं केतुः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत् दानेनानेन सुप्रीतः केतुः स्यात् तस्य सौख्यदः वत्सरं प्रयता भूत्वा
पूजयित्वा विधानतः मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचित् भयं भवेत्। अथ श्री नवग्रह स्तोत्रम्। जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति। नरनारी नृपाणां च भवेद्दुःस्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनम् ग्रहनक्षत्रजः पीडास्तस्कराग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो ब्रूते न संशयः। अथ श्री हनुमत् स्तोत्रम्। नमः श्रीरामभक्ताय अक्षविध्वंसनाय च नमो रक्षः पुरीदाः कारिणे वज्रधारिणे जानकी हृदयत्राण कारिणे करुणात्मने सीताविरहतप्तस्य श्रीरामस्य प्रियाय च नमोऽस्तु ते महावीर रक्षास्मान्मज्जतः क्षितौ नमो ब्रह्मणदेवाय वायुपुत्राय ते नमः नमोऽस्तु रामभक्ताय गोब्राह्मणहिताय च नमोऽस्तु रुद्ररूपाय कृष्णवक्त्राय ते नमः अञ्जनीसूनवे नित्यं सर्वव्याधिहराय च नागयज्ञोपवीताय प्रबलाय नमोऽस्तु ते स्वयं समुद्रतीर्णाय सेतुबन्धनकारिणे श्रीगणपति शनि राहु केतु नवग्रह हनुमत् देवार्पणमस्तु। अथ श्री संतान गणपति स्तोत्रम्। नमोऽस्तु गणनाथाय सिद्धिबुद्धियुताय च सर्वप्रदाय देवाय पुत्रवृद्धिप्रदाय च गुरुदराय गुरवे
गोप्त्रे गुह्यासितायते गोप्याय गोपिताशेष भुवनाय चिदात्मने विश्वमूलाय भव्याय विश्वसृष्टिकराय ते नमो नमस्ते सत्याय सत्यपूर्णाय शुण्डिने एकदन्ताय शुद्धाय सुमुखाय नमो नमः प्रपन्नजनपालाय प्रणतार्तिविनाशिने शरणं भव देवेश सन्ततिं सुदृढा कुरु भविष्यन्ति च ये पुत्रा मत्कुले गणनायक ते सर्वे तव पूजार्थं निरतः शुरवरो मतः पुत्रप्रदमिदं स्तोत्रं सर्वसिद्धिप्रदायकम् अथ श्री शनि स्तोत्रम्। ॐ अस्य श्री शनैश्चर स्तोत्रस्य दशरथ ऋषिः शनैश्चरो देवता त्रिष्टोपछन्दः शनैश्चर प्रीत्यर्थं जपे विनियोगः। दशरथ उवाच कोलोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुरः किं पुरुषोरगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्रः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशाः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्माशगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधारिग्यजुः साममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि दश नामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचिद् भविष्यति। अथ श्री राहु स्तोत्रम्। नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहम्। नमस्ते सर्वभक्ष्याय घोररूपाय वै नमः। त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवः। मर्त्यलोके भवान् प्रीतः संसारजनतारकः।
कूटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशाद्भस्मी भवन्ति क्षणमात्रकाम् धूम्रवर्णो भवान् राहु रक्ताक्षः पिङ्गलोपमः क्रूरग्रहस्तथा भीमो यमरूपो महाबलः यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके दशमैकादशे चैव तस्य श्रेयः करोत्पलम् अन्नं खड्गं च यद्दत्तं राहवे सुफलप्रदम् पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत् कृमिकीटपतङ्गेषु चरन्तं सचराचरं गोदानं भूमिदानं च ह्यन्नं वस्त्रं च दापयेत् सौवर्णरौप्यदानं च कन्यादानं च तत्क्षणात् एतद्दानं च सम्पूर्ण राहुमोक्षकरं नृणाम् अस्य स्तोत्रस्य माहात्म्यात् राहुपीडा विनश्यति रक्ताक्षो धूम्रवर्णाभो विजितारिर्महाबलः अबाहुश्चान्तरिक्षस्थः सौराहुः प्रीयतां मम। अथ श्री केतु स्तोत्र। ओम अस्य श्री केतु स्तोत्र महामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः केतुर्देवता केतुप्रसाद सिद्ध्यर्थे जपे विनियोगः। गौतम उवाच मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतुः स्तोत्रमनुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम् गुह्याद्गुह्यतमं केतुः ब्रह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षश्च चतुर्थो ज्ञानदायकः पञ्चमः कपिलाक्षश्च षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भश्च धूम्रवर्णोष्टमस्तथा नवमः कृत्तकण्ठश्च दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशैते महाक्रूराः सर्वोपद्रवकारकाः पर्वकाले पीड्यन्ति दिवाकरनिशाकरौ। नाम द्वादशकं स्तोत्रं केतोरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतुः प्रसीदति। कुलुक्थ्यधान्ये विलिखेत् षट्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिखेत् च विधानतः। नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः। स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनं। केतुः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत्। दानेनानेन सुप्रीतः केतुः स्यात् तस्य सौख्यदः। वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः। मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन
न कदाचिद् भयं भवेत्। अथ श्री नवग्रह स्तोत्रम्। जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम्। प्रियङ्गुकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम्। देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति। नरनारी नृपाणां च भवेद्दुःस्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनम्। ग्रहनक्षत्रजः पीडास्तस्कराग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो ब्रूते न संशयः। अथ श्री हनुमत् स्तोत्रम्। नमः श्रीरामभक्ताय अक्षविध्वंसनाय च नमो रक्षः पुरीदाः कारिणे वज्रधारिणे जानकी हृदयत्राण कारिणे करुणात्मने सीताविरहतप्तस्य श्रीरामस्य प्रियाय च नमोऽस्तु ते महावीर रक्षास्मान्मज्जतः क्षितौ। नमो ब्रह्मणदेवाय वायुपुत्राय ते नमः। नमोऽस्तु रामभक्ताय गोब्राह्मणहिताय च नमोऽस्तु रुद्ररूपाय कृष्णवक्त्राय ते नमः। अञ्जनीसूनवे नित्यं सर्वव्याधिहराय च नागयज्ञोपवीताय प्रबलाय नमोऽस्तु ते। स्वयं समुद्रतीर्णाय सेतुबन्धनकारिणे श्रीगणपति शनि राहु केतु नवग्रह हनुमत् देवार्पणमस्तु। अथ श्री संतान गणपति स्तोत्रम्। नमोऽस्तु गणनाथाय सिद्धिबुद्धियुताय च सर्वप्रदाय देवाय पुत्रवृद्धिप्रदाय च गुरुदराय गुरवे गोप्त्रे गुह्यासिताय ते गोप्याय गोपिताशेष भुवनाय चिदात्मने विश्वमूलाय भव्याय
विश्वसृष्टिकराय ते नमो नमस्ते सत्याय सत्यपूर्णाय शुण्डिने एकदन्ताय शुद्धाय सुमुखाय नमो नमः प्रपन्नजनपालाय प्रणतार्तिविनाशिने शरणं भव देवेश सन्ततिं सुदृढा कुरु भविष्यन्ति च ये पुत्रा मत्कुले गणनायक ते सर्वे तव पूजार्थं निरतः शूरवरो मतः पुत्रप्रदमिदं स्तोत्रं सर्वसिद्धिप्रदायकम् अथ श्री शनि स्तोत्रम्। ॐ अस्य श्री शनैश्चर स्तोत्रस्य दशरथ ऋषिः शनैश्चरो देवता त्रिष्टोपछन्दः शनैश्चर प्रीत्यर्थं जपे विनियोगः। दशरथ उवाच कोलोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुराः किं पुरुषोरगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशाः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्माशगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधा ऋग्यजुः साममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि दश नामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचिद् भविष्यति। अथ श्री राहु स्तोत्रम्। नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहम्। नमस्ते सर्वभक्ष्याय घोररूपाय वै नमः। त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवः। मर्त्यलोके भवान् प्रीतः संसारजनतारकः। कूटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशाद्भस्मी भवन्ति क्षणमात्रकम्। धूम्रवर्णो भवान् राहु
रक्ताक्षः पिङ्गलोपमः क्रूरग्रहस्तथा भीमो यमरूपो महाबलः यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके दशमैकादशे चैव तस्य श्रेयः करोत्पलम् अन्नं खड्गं च यद्दत्तं राहवे सुफलप्रदं पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत् कृमिकीटपतङ्गेषु चरन्तं सचराचरं गोदानं भूमिदानं च ह्यन्नं वस्त्रं च दापयेत् सौवर्णरौप्यदानं च कन्यादानं च तत्क्षणात् एतद्दानं च सम्पूर्ण राहुमोक्षकरं नृणाम् अस्य स्तोत्रस्य माहात्म्यात् राहुपीडा विनश्यति रक्ताक्षो धूम्रवर्णाभो विजितारिर्महाबलः अबाहुश्चान्तरिक्षस्थः सौराहुः प्रीयतां मम। अथ श्री केतु स्तोत्र। ओम अस्य श्री केतु स्तोत्र महामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः केतुर्देवता केतुप्रसादसिद्ध्यर्थे जपे विनियोगः। गौतम उवाच मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतुः स्तोत्रमनुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम् गुह्याद्गुह्यतमं केतुः ब्रह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षश्च चतुर्थो ज्ञानदायकः पञ्चमः कपिलाक्षश्च षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भश्च धूम्रवर्णोष्टमस्तथा नवमः कृत्तकण्ठश्च दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशैते महाक्रूराः सर्वोपद्रवकारकाः पर्वकाले पीड्यन्ति दिवाकरनिशाकरौ। नाम द्वादशकं स्तोत्रं केतोरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतुः प्रसीदति। कुलुख्यधान्ये विलिखेत् षट्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिखेत् च विधानतः। नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः। स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनं। केतोः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत्। दानेनानेन सुप्रीतः केतुः स्यात् तस्य सौख्यदः। वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः। मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचित् भयं भवेत्। अथ श्री नवग्रह स्तोत्रम्। जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं
तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति नरनारी नृपाणां च भवेद्दुःस्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनम् ग्रहनक्षत्रजः पीडास्तस्कराग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो ब्रूते न संशयः। अथ श्री हनुमत् स्तोत्रम्। नमः श्रीराम भक्ताय अक्षविध्वंसनाय च नमो रक्षः पुरीदाह कारिणे वज्रधारिणे जानकी हृदयत्राण कारिणे करुणात्मने सीताविरहतप्तस्य श्रीरामस्य प्रियाय च नमोऽस्तु ते महावीर रक्षास्मान्मज्जतः क्षितौ नमो ब्रह्मणदेवाय वायुपुत्राय ते नमः नमोऽस्तु रामभक्ताय गोब्राह्मणहिताय च नमोऽस्तु रुद्ररूपाय कृष्णवक्त्राय ते नमः अञ्जनीसूनवे नित्यं सर्वव्याधिहराय च नागयज्ञोपवीताय प्रबलाय नमोऽस्तु ते स्वयं समुद्रतीर्णाय सेतुबन्धनकारिणे श्रीगणपति शनि राहु केतु नवग्रह हनुमत् देवार्पणमस्तु। अथ श्री संतान गणपति स्तोत्रम्। नमोऽस्तु गणनाथाय सिद्धिबुद्धियुताय च सर्वप्रदाय देवाय पुत्रवृद्धिप्रदाय च गुरुदराय गुरवे गोप्त्रे गुह्यासिताय ते गोप्याय गोपिताशेष भुवनाय चिदात्मने विश्वमूलाय भव्याय विश्वसृष्टिकराय ते नमो नमस्ते सत्याय सत्यपूर्णाय शुण्डिने एकदन्ताय शुद्धाय
सुमुखाय नमो नमः। प्रपन्नजनपालाय प्रणतार्तिविनाशिने शरणं भव देवेश सन्ततिं सुदृढा कुरु। भविष्यन्ति च ये पुत्रा मत्कुले गणनायक ते सर्वे तव पूजार्थं निरतः शूरवरो मतः। पुत्रप्रदमिदं स्तोत्रं सर्वसिद्धिप्रदायकम्। अथ श्री शनि स्तोत्रम्। ॐ अस्य श्री शनैश्चर स्तोत्रस्य दशरथ ऋषिः शनैश्चरो देवता त्रिष्टोपछन्दः शनैश्चर प्रीत्यर्थं जपे विनियोगः। दशरथ उवाच कोलोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुराः किं पुरुषोरगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्राः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशाः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्माशगुडान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधा ऋग्यजुःसाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। शन्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि दश नामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचिद् भविष्यति। अथ श्री राहु स्तोत्रम्। नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहम्। नमस्ते सर्वभक्ष्याय घोररूपाय वै नमः। त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवः। मर्त्यलोके भवान् प्रीतः संसारजनतारकः। कूटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशात् भस्मी भवन्ति क्षणमात्रकम्। धूम्रवर्णो भवान् राहु रक्ताक्षः पिङ्गलोपमः। क्रूरग्रहस्तथा भीमो यमरूपो महाबलः। यस्य स्थाने पञ्चमेऽपि
षष्ठे चैव तृतीयके दशमैकादशे चैव तस्य श्रेयः करोत्पलम् अन्नं खड्गं च यद्दत्तं राहवे सुफलप्रदम् पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत् कृमिकीटपतङ्गेषु चरन्तं सचराचरम् गोदानं भूमिदानं च ह्यन्नं वस्त्रं च दापयेत् सौवर्णरौप्यदानं च कन्यादानं च तत्क्षणात् एतद्दानं च सम्पूर्ण राहुमोक्षकरं नृणाम् अस्य स्तोत्रस्य माहात्म्यात् राहुपीडा विनश्यति रक्ताक्षो धूम्रवर्णाभो विजितारिर्महाबलः अबाहुश्चान्तरिक्षस्थः सौराहुः प्रीयतां मम। अथ श्री केतु स्तोत्र। ओम अस्य श्री केतु स्तोत्र महामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः केतुर्देवता केतुप्रसाद सिद्ध्यर्थे जपे विनियोगः। गौतम उवाच मुनीन्द्रसूत तत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतुः स्तोत्रमनुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम् गुह्याद्गुह्यतमं केतुः ब्रह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षश्च चतुर्थो ज्ञानदायकः पञ्चमः कपिलाक्षश्च षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भश्च धूम्रवर्णोष्टमस्तथा नवमः कृत्तकण्ठश्च दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशैते महाक्रूराः सर्वोपद्रवकारकाः पर्वकाले पीड्यन्ति दिवाकरनिशाकरौ। नाम द्वादशकं स्तोत्रं केतोरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतुः प्रसीदति। कुलुक्थ्यधान्ये विलिखेत् षट्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिखेत् च विधानतः। नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः। स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदम् ब्राह्मणं श्रोत्रियं शान्तं पूजयित्वा कुटुम्बिनं। केतुः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत्। दानेनानेन सुप्रीतः केतुः स्यात् तस्य सौख्यदः। वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः। मूलमष्टोत्तरशतं ये जपन्ति नरोत्तमाः तेषां केतुप्रसादेन न कदाचित् भयं भवेत्। अथ श्री नवग्रह स्तोत्रम्। जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं
नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति नरनारी नृपाणां च भवेद्दुःस्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनं ग्रहनक्षत्रजः पीडास्तस्कराग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो ब्रूते न संशयः। अथ श्री हनुमत्स्तोत्रम्। नमः श्रीरामभक्ताय अक्षविध्वंसनाय च नमो रक्षः पुरीदाह कारिणे वज्रधारिणे जानकी हृदयत्राण कारिणे करुणात्मने सीताविरहतप्तस्य श्रीरामस्य प्रियाय च नमोऽस्तु ते महावीर रक्षास्मान्मज्जतः क्षितौ नमो ब्रह्मणदेवाय वायुपुत्राय ते नमः नमोऽस्तु रामभक्ताय गोब्राह्मणहिताय च नमोऽस्तु रुद्ररूपाय कृष्णवक्त्राय ते नमः अञ्जनीसूनवे नित्यं सर्वव्याधिहराय च नागयज्ञोपवीताय प्रबलाय नमोऽस्तु ते स्वयं समुद्रतीर्णाय सेतुबन्धनकारिणे श्रीगणपति शनि राहु केतु नवग्रह हनुमत् देवार्पणमस्तु।